पैसे चाहिए हवा ना आ रहा है। इदं ब्रह्मसूत्रकं भोस्वः नागेश्वरनाथ धर्म सदा शिवाय नमः। भस्म चढ़ाइए, भस्म लाल चंदन। बाबे के संतो में लपेट भाई पानी। अरे भाई वीडियो का तो ना है। हाँ वीडियो का में मत जाती है ना रे। दुनिया में राम जगह दे। याय च नमः काढ्याय चैत्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैजन्ताय च नमः कोट्याय च वट्याय च नमो विद्याय च रव्याय च नमो मेघ्याय च विद्याय च नमो वर्घ्याय च वर्घ्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संघवे च पशुपतये च नमो ग्राय च भीमाय च नमो ग्रीवधाय च दूरेवधाय च नमो हंत्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोद्भवाय च नमः शंकराय च वैस्कराय च नमः शिवाय च शिवतराय च नमः वार्याय च नमः प्रतरणाय च उत्तरणाय च नमस्तेभ्याय च कुल्याय च नमः सभ्याय च भेन्याय च नमः सिगत्याय च प्रवासाय च नमः विभूषिलाय च क्षयनाय च नमः कपर्दिने च पुलस्ताय च नमः हिरण्याय च प्रवध्याय च नमो प्रत्याय च गोष्ठाय च नमस्तल्प्याय च गेज्याय च नमो हृदयाय च निवेश्याय च नमः काट्याय च कवरेशाय च नमः स्वस्याय च हरित्याय च नमः पाघुंसव्याय च रसाय च नमो लोप्याय चोलप्याय च नमः ऊर्ध्याय च शोभ्याय च नमः पर्णाय च पर्णसदाय च नमो उद्गुर्मानाय च विघ्नते च नमः आगिनते च प्रगीयते च नमः इकुभ्यो धनुष्कृभ्यो नमो नमो वहगिरिकेभ्यो देवानागुणहृदयेभ्यो नमो विचिनकेभ्यो नमो विचिनकेभ्यो नमः निरतेभ्यः द्रापे अंधसस्पदे दरिद्रनीललोहिता साम्प्रजानां मेघं वसूनां तेर्मारोङ्गमोचनः किञ्चन ममता इमारुद्राय तवसे कपदिने च द्वीराय प्रभराम